गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि
तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्
हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत
आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम्
ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे
कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां
त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्।
गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। गणानां त्वां गणपतिगुं हवामहे कविं कवीनाम् उपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्।